कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय मगाराजाय नमः कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी शहीदं नमामि भवं भवानी शहीदं नमामि भवं भवानी शहीदं नमामि आराधितं समर्पयामि कर्पूरनीराजनं सन्दर्शयामि रक्षां धारयामि पूर्णमदं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरि ओम दत्सत् सर्वं भगवत् श्री नित्यानंद परमशिव पादुकार्पणमस्तु।